रेकार्डिङ्ग् योजयामि। अस्तु, सम्यक्, उत्तमम्। तत्र आद्या सैफोन् नाम किम्? नाम प्रथमनाम। Yeah, I'll change. Raghunath. So first thing that you need to do in the class is change the name. First thing, that's it. That's तद् करणीयम्। अस्तु वा? I do not want last time also, just first time. तत्र किं भवति, तेन सुलभं भवति। अस्तु, अग्रे सरामः। तत्र आत्रेय, पठामि संस्कृतं नित्यं, प्रथमश्लोकः। वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरम्। सम्यक्, तदेव वदतु, मन्दं वदतु पुनः। पठामि संस्कृतं नित्यं, तथा। अस्तु वा? पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरम्। उत्तमं, ध्यायामि। ध्यायामि, अस्तु वा? तर्हि द्वितीयश्लोकः, मीरा महोदय, द्वितीयश्लोकं वदतु, संस्कृतस्य प्रसाराय। I mean, Meera, you said, please. Veena or Meera? मीरा, मीरा। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं, संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। सम्यक्। रघुनाथ, तृतीयं श्लोकं वदति वा? संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम्। सम्यक्। लावण्या भगिनी, चतुर्थं श्लोकं। लावण्या भगिनी, अन्य कृपया म्यूट् कुर्वन्तु, म्यूट् कुर्वन्तु, तेन। लावण्या भगिनी, चतुर्थं श्लोकं वदति वा? लावण्या भगिनी, न श्रूयते। I cannot hear. Is it okay पुनः now? वदतु। Because I'm on a train actually. I'm returning from work on a train. अस्तु अस्तु, चिन्ता मास्तु। I think she is traveling. अस्तु अस्तु अस्तु। But I'm able to listen to you. But you cannot listen to me, I think. No, we can hear you, no problem. अस्तु, देविका भगिनी, चतुर्थं श्लोकं वदति वा? Yes. हिंदू धर्मं समाजं च पवित्रां संस्कृति तथा संरक्ष्य ननु क्रियां विश्वं शांति समन्वितं शांति समन्वितं। शांति समन्वितं। सम्यक्, उत्तमं। तर्हि तत्र सुरससुबोधा गीतं कः गायते? तत्र जय गणेश मैत्रेयी। अस्तु, उत्तमं। कः गायति, कः अनुगायति? अहं गायति। भवती गायति। अहं गायामि। अनन्तरं जय गणेशः अनुगायति। अस्तु, सम्यक्, करोतु। सुरससुबोधा विश्वमनोज्ञा ललिता हृद्या रमणीया अमृतवाणी संस्कृतभाषा नैव क्लिष्टा न च कठिना नैव क्लिष्टा न च कठिना कवि कोकिल वाल्मीकि विरचिता रामायण रमणीय कथा अतीव सरला
अतीव सरला मधुरमञ्जुला नैव क्लिष्टा न च कठिना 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 व्यासविरचिता गणेशलिखिता व्यासविरचिता गणेशलिखिता महाभारते पुण्यकथा महाभारते पुण्यकथा कौरवपाण्डवसङ्गरमथिता कौरवपाण्डवसङ्गरमथिता नैव क्लिष्टा न च कठिना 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 कुरुक्षेत्रसमराङ्गणगीता कुरुक्षेत्रसमराङ्गणगीता विश्ववन्दिता भगवद्गीता विश्ववन्दिता भगवद्गीता अमृतमधुरा कर्मदीपिका अमृतमधुरा कर्मदीपिका नैव क्लिष्टा न च कठिना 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 कविकुलगुरुनवरसोन्मेषजा कविकुलगुरुनवरसोन्मेषजा ऋतुरघुकुमारकविता ऋतुरघुकुमारकविता विक्रमशाकुन्तलमालविका विक्रमशाकुन्तलमालविका नैव क्लिष्टा न च कठिना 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 सम्यक् उत्तमम् सो तर्हि गृहपाठविषये चिन्तयामः गृहपाठः होम्वर्क् तत्र सो तत्र प्रथमः अंशः आसीत् अहं वाट्साप् प्रेषितवान् आसम् तत्र किमिति अभ्यासपुस्तके एतान् पुटान् पठन्तु इति तत्र मित्राः उक्तवन्तः ओ अहं देवनागरी न जानामि तर्हि देवनागरी न जानामि तदर्थमेव यत् भवान् प्रेषयति अहं न अवगच्छामि तदर्थमेव अहं किमपि न करोमि I do not know Devanagari, so whatever you send I cannot read, so I won't do anything इति मित्राः सूचितवन्तः तथा नास्ति किमर्थम् इत्युक्ते अभ्यासपुस्तके एतान् पुटान् पठन्तु इति तद् देवनागर्याम् अस्ति अनन्तरं यदस्ति PP 1 to 113 P18 that is not in Devanagari, that is in English, right? So you should be able to read that and then understand in Abhyasa Pustakam pages 1 to 13 and P18 I have to read iti. And Abhyasa Pustake tatta kim asti both in Devanagari and Roman script, both are there. So you cannot give an excuse that I do not know Devanagari. You understood? So have you read page 1 to 13 this week? How many of you read page 1 to 13 and 18? So tatra Meera Bhagini Raghavaha Raghava astu antam Shrikanta kaha prashnaha bhavatah bhavatah mukam drashtum na shaknumaha vayam Shrikanta तत्र भवतः पृष्ठतः प्रकाशः अस्ति भवतः मुखे तु अन्धकारः अस्ति किमपि करोतु प्रश्नः अस्ति वा श्रीकान्त भवतः प्रश्नं नास्ति नास्ति अस्तु तर्हि पुनः एवं कुर्मः ये न कृतवन्तः न पठितवन्तः इत्युक्ते यत् गृहपाठरूपेण अहं सूचितवान् पेज 1 to 13 and page 18 could not read. Okay, this week I did not read those pages from Abhyasa Pustakam. Prathamam, all of you have Abhyasa Pustakam, right? Yeah. Is anybody here who doesn't have Abhyasa Pustakam? Everybody has it. Astu. So
Those people who did not do that first point in the homework, page 1 to 13 and 18. Krupaya, evam kurvanto. Maitreyi, Jai Ganesh, Anantaram. Umeshaha, Anantaram. I could not do 2 Priya. pages. No, hold. I couldn't do. I'm not sure if I did it right. Yeah, hold. So when I say page 1 to 13 and page 18, it means that I have done all of it at the Arthaha. If I have done 2 pages, 3 pages, I couldn't do last paragraph, you have not done it, basically. So, Astu. Priya Bhagini, Ramya Bhagini, Anantaram Anant Mohodayaha, 2 of them, Subhashri and Lavanya. We do not know because they are video off, audio off. So we will take it for granted that they have not done the homework. Astu. So, Tarhi, etat karaniyam. If you do not read, then you will be back by 1 week. If you want to be back by 1 week, every week, that's okay with me. It's up to you. If you want to be on par with everybody else, do not want to lag behind, then you have to read. Reading. I'm not asking about practice, find another person, or find a mirror, all those things, ideas I gave. Not that one. I just pick up the book and read. 13 pages. You know how much time it takes? 13 pages? Probably for you guys, because you are starting, and also some of you do not know Devanagari, so you have to read in Roman script. And reading in Roman script is not that easy, understand, because you do not know whether you are pronouncing it properly or not. Understand all those difficulties. So I would say it may take up to an hour, right? Maybe 2 hours. So 13 pages plus 1. So we're talking about 14 pages total. 14 pages, I would say, not 2 hours. I would say, but maybe an hour and a half. So reading means what? Every word you have to read. Okay, that's the only way. And also reading what? Not like this. No, sometimes we pick up a book. How do we read? This is what we read, right? No, reading means what? This is how I would want you to read. Mama nama Sureshah. Bhavataha nama kim? Mama nama Rama. Ramaha. Mama nama Sureshah. Bhavatyaha nama kim? Mama nama Lata. That is how. So that somebody, next to you, hey, can you keep it low? That person should tell you that loud you should be. Got it? Only then you will get it. But if you just, do the quick glance like this, you won't get it. It's as good as not reading. So whenever I say read these pages, read the pages, okay? That way at least you will know what has been covered in the class until that point of time. From beginning till that point of time. Got it? Astu. Saha prathama vishayah asit. Gruhapatasya. Antaram dvitiya vishayah. Tatra. Dvitiya vishayah kaha. Etato Angla bhasha eva asti. Dvitiya vishayah. There is no Devanagari. So those people who do not know Devanagari, you cannot even complain, because the entire thing is, if you one or two words are there in Devanagari, everything. It says a total of 36 verbs are there in column 1 of the verb table, that is pages 5 and 6 or pages 7 and 8, depending upon whether you know Devanagari or not. And there are 12 words in the above sahasa. Above means you have to go to the previous post that I have sent, etc. list. See item 2C above. This means you can make and say 12 times 36, that is 436, 2-word sentences. So what does it mean? For example, what is the first verb? Tatra Panchame Pute, 12 page handout madhye, Prathama column madhye, Prathamam Kriyapadam kim? Patati. Pathatu. Pathati.
Pathatu na Pathati. Patati. Oh, Pathatu second column abhavat. Like first column. Pathati. Antaram saha iti asti. Saha pathati. Patati. Ta Ta pathati. patati. Tat pathati. You may ask, what is this tat pathati? How do we, what does it mean? It means tat pathati, nothing else. Remember that Disney movie Cars? Have you seen that movie? No, No? no, I haven't. Yes, It doesn't matter whether you have seen it. But anyway, in the te kim kurvanti tatra vastu bhavati tannimittam tatra kimapi patram bhavati tadeva tat pathati tatra tasya nama kim lightning veena kimapi Equine. Yes. tat karyanam pathati tatha chintayamah चिंता नास्ति तो एवं 436 sentences कृतवन्तः वा के कृतवन्तः who has done all 436 मीरा भगिनी कृतवती अनन्तरं I देविका did भगिनी भवती कृतवती वा 250 to 300 words. words no sentences we are talking Sentence, about yeah, 250 to 300. Saha, eshaha, sa, sa. तत् करणीयम् अस्तु वा यदि कुर्वन्ते आगच्छति तत्र पुनः I do not know what do not know all तत्र देवनागरी रोमन स्क्रिप्ट अस्ति लिस्ट अस्ति तावदेव take A and put B together A B A C A D तावदेव अन्यत् किमपि नास्ति it's not rocket science so समयः दातव्यः अपरमपि पुनः किम् उक्तवान् अस्मि you don't have to find specific time उदाहरणं you had an appointment, for example, doctor's appointment. Take with you this book and the 12-page handout. In the Satyam, in the lobby of a dentist, you can't keep read loud, understand, but you can read it a little bit. Saha patati, eshaha gacchati. You can read that. That's okay because anyway there'll be some background music coming. Nobody will hear you. Karaniyam. Astu va? So, ye janaha na krutavantaha, those people who, so homework is always cumulative. Just like, remember, in India, in colleges, when you do not pass a subject in a first year degree, a second year degree, you carry over that, right? Remember? Like that. The homework is carries over. If you didn't do last week's homework, that homework plus this week's homework. Tatha. अस्तु अग्रे सरामः सो तर्हि तद् द्वितीयं भवति using aham and the appropriate forms gachhami agachhami of the same 36 verbs make 36 sentences. It's very simple. Pathati pathami aham pathami aham kridami aham bhavami aham asmi. Then the question comes, but where is this? Gacchati, I can see pathati, but where is pathami? I don't see it in the table. But it is there actually. So what do you see in first column first? Column 1? Pathati. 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 Pashyati. Column 2? Pathatu. Pathatu. Column 2 is pathatu. Astu va? So row 1 is pathati. What's row 2? Kridati. Kridati. Between pathati and kridati, what do you see? Space. It ends in T. Line. Between pathati and kridati, what do you see? Line. So somebody says line, somebody says space. What is right? It ends in T. Is there anything else between that? It is there. You have to be really careful. Pathami. It ends in T. There's actually pathami is there. But that only thing you need divya drushti for. Divya drushti asti tadhi bhavantah padhitum shaknuvanti. Tatra Harry Potter movie jananti kila? Tatra Harry Potter movie madhye यदा सः आरम्भे प्रथमवारं गच्छति मैजिक स्कूल तत्र ट्रेन स्टेशन अस्ति तत्र किमपि 1.25 वा 1.5 किमपि भवति किल बिट्वीन् टु प्लाट्फार्म्स् तथा एतद्
भवन्तः किञ्चित् चिन्तयन्ति केवलं पठति पठामि below that अनन्तरं क्रीडति क्रीडामि भवति भवामि अस्ति अस्मि दिव्यदृष्टिः आवश्यकी अस्तु वा सो तत्र वाक्यानि कृतवन्तः वा भवन्तः अहं वाक्यानि कृतवन्तः वा न वा कः कृतवान् कोऽपि न कृतवान् अस्तु so you all of you have as a group abandoned point 3 of the homework astu uttamam so tarhi point 4 keep on saying two sentences as mentioned in items 3b and 3c as follows itukte combine kurvantu iti udaharanam बालकः गच्छति अहं गच्छामि बालिका पठति अहं पठामि two sentences अस्तु वा so if you had done this you would have 1 week ahead now that you have not done it you are 1 week behind Shanti Bhagini Kim Yeah, I have want a little bit of a clarification on the patati and patami. How do you come to that? तदेव इदानीं तदेव अभ्यासं कुर्मः अस्तु वा इदानीं वाक्यद्वयं वदामः वयं सर्वे सो तत्र 12 पेज् हैण्डौट् अस्ति किल ओपन् कुर्वन्तु पेज् 5 देवनागरीं जानन्ति देवनागरीं न जानन्ति पेज् 6 अस्तु वा सारी पेज् 7 क्षम्यतां तर्हि तत्र वयं किं कुर्मः तत्र एवं कुर्मः केवलं कालम् 1 कालम 2 मास्तु कालम 3 मास्तु किमपि मास्तु केवलं कालम 1 पश्यामः तत्र वाक्यद्वयं कुर्मः कथं कुर्मः किमपि सः पठति अथवा सा पठति एषः पठति एषा पठति अथवा रामः पठति पार्वती पठति किमपि तथा वदामः पठति इति एकं वाक्यम् अनन्तरम् अहं पठामि अवगतं वाक्यद्वयम् अस्तु अहं तत्र क्रमशः गच्छामः अस्तु वा अहं पठति तत्र वदामि अमूल्य महोदय भवान् क्रीडति इति वदतु अनन्तरं तत्र भवती अस्ति विल् स्किप् दोस् टु अनन्तरं नंबर 5 यद् भवति तद् अहं वदामि कः वदतु इति वाक्यद्वयं सः जनः वदतु तथा क्रमशः वयं सर्वे वाक्यद्वयं वदामः तत्र पठति ति इति एकं वाक्यं पठामि इति एकं वाक्यम् अस्तु वा उदाहरणं रामः पठति अहं पठामि अमूल्य महोदय क्रीडति बालकः अहं क्रीडामि बालकः क्रीडति अहं क्रीडामि उत्तमं देविका भगिनी अनन्तरं भवती मास्तु अस्ति मास्तु स्किप दोस् टु अग्रे गच्छतु सीता लिखति अहं लिखामि उत्तमं मीरा महोदय कदाति बालका कथा खादति खादति अहं खादामि सो भवती तत्र किं पश्यति पेज 7 और पेज 5 पेज 5 रोमन स्क्रिप्ट पेज 5 सो अस्तु इत्युक्ते देवनागरी पठति भवति अस्तु राघवन् महोदय अहं मिलामि न प्रथमं तु ति ओके रामः मिलति अहं मिलामि सम्यक् प्रथमं ति अनन्तरं मि अस्तु वा रम्या भगिनी शीघ्रं निर्मला हसति अहं हसतिमि न भगिनी हसति हसामि all of you pay attention to other पुनः अहं पूर्वमपि उक्तवान् when somebody else is saying you be on mute you also say the same thing उदाहरणं
Raghavan Mohodaya Milati iti uktvan. Tada Ramya should have, I don't know whether Ramya said or not, you also should have said, whatever Raghavanji said, Ramaha Milati, Aham Milami. Should keep on saying it, the same thing. Astu va? Ha, Ramya Bhagini, punaha. Nirmala hasati aham hasami. Ha, Samyak, Richa Bhagini. Radha nindati aham nindami. Samyak, Kiran. Parvati dhavati aham dhavami. Samyak, Jai Ganesh. Lakshmanah patati aham patami. Samyak, Maitreyi. Modi ji nayati aham nayami. Samyak, Shanti Bhagini. Anayati, right? Anayati. Anayati, sorry. Anayati. Just 1 minute, 1 minute. So all of you who are who have to use the Roman script, so what you need to do is you not now, later on during online, bhavantah kim kurvanti itukte, look for IAST transliteration system. IAST transliteration system, and that will tell you, for example, when there is a line above a particular vowel, it means a long vowel. Okay, those kind of things, and then particularly, major difference occurs because of da, tha, da, dha, na, da, tha, da, dha, na. So that's where because only T and D are there, they have to be used in one form. Tadasti. Anantaram, sha, sha, sa. So, because only S is there in English, and that has to, somehow denote all the 3 letters. Tadarthameva tatra difference bhavati. Anyatha tu samanyam. Tatra. It's all very similar. So, only for ta, tha, da, ta, tha, da, dha, na, ta, tha, da, dha, na. And then the last 5 letters, ka, kha, ga, gha, nga, cha, cha, ja, jha, nya, ta, ta, da, dha, na, ta, tha, da, dha, na. Those 4 of them, the last letters. So they have to be again denoted only by N, and somehow you will have some kind of a notation there. So if you can look into that, then you will be able to read it properly. Astu va? Ha. Shanti Bhagini, punaha. Okay. Sita anayati aham anayami. Samyak, uttamam. Veena Bhagini. Kaushalya padati aham vadami. Samyak, Priya Bhagini. Shighram. Siddhant smarati aham smarami. So everybody else is repeating, right? When I say, you should keep on repeating. Don't do multitasking. Okay, be here in the class, attentive. Sham. Sham Mohodaya. Lakshmanah smarati aham smarami. Smarami. Samyak. Nandita. Shikshakah gacchati aham gacchami. Samyak. Shrikanta. Karyanam agachati aham agachami. Samyak. Ram. Dhatu, right? Each dhatu. Okay? Ichchati. I'm still catching up with my. Chinda. Ichchati. Bhavani ichchati, aham ichchami. Ichchami. Cha. Tatra cha. Mahaprana. Dvitiya chakaraha mahapranaha. Ichchami. Samyak. Uttamam. Umesha.
Ram Uchistati Uttishtati. Uttishtati Aham Uttishtami. Samyak uttamam. Ritu. Pipati. Saha pibati aham pibami. Samyak. Raghunatha. Tyajati. गोविन्दः त्यजति अहं त्यजामि सम्यक् गोविन्दः होमवर्क् त्यजति अहं होमवर्क् त्यजामि अस्तु बालाजी रामः जनति अहं जानामि. जानाति पश्यतु तत्र जानाति. see after after J that A and after N that again that A they have a line above. That means it's a long. Janati. Yeah. Ramah janati aham janami. Samyak uttamam. Ananta. Ramah karoti aham karomi. Uttamam. Kalpana Bhagini. Kalpana Bhagini, unmute. एषा स्वीकरोति अहं स्वीकरोमि सम्यक् आत्रेय प्रथमं ति अनन्तरं मि राम शृणोति शृणोति अहं शृणोमि पुनः वदतु राम शृणोति अहं शृणोमि रामः शृणोति रामः शृणोति अहं शृणोमि सम्यक् हरिप्रिये रेखा गृह्णाति अहं गृह्णामि सम्यक् शुभाश्री सीता खादति अहं खादामि खादति वा Oditi. it's in the it's the same are we Shubhashri, where are you in the class? Yeah, my video is not working, sir. That's okay. No, we're talking about the list of the verbs. Okay. You have to go accordingly. That's why I said, are you here? Yeah, I'm listening to the class. I'm there, but I was trying my video, so I don't have the book open. I'm opening it now. Okay. Astu. Samyak. Lavanya. Lavanya? Yeah, I'm there. Can you hear me, sir? She's traveling. Astu. Chindamastu. No, I can do it. Okay. Saha shaknoti aham shaknomi. Samyak. Uttamam. See, I expect a lot of things from you. Okay, so that's why I'm tough. So don't think otherwise. This is a class. I'm a teacher and you're students. So I want you to do well. Tadarthameva kadachit kimartham govindah nindati iti ma chintayantu. Astu va? Astu agre. Idanim punaha kurmaha. Idanim tu vayam tata kriyapada koshtakam na pashyamaha. Astu va? We won't look at the that 12-page handout. Manasi yadagacchati kimapi kriyapadam. Gacchati, agacchati, pathati, likhati, vadati, hasati. Kimapi bhavatu. Upavishati, uttishtati, kimapi bhavatu. Punaha evameva vakyadvayam kurmaha. Katham Ramaha gacchati aham gacchami iti. Astu va? Shighram vaktavyam. No looking. Pustakamapi mastu. 12-page handout mein mastu. You look at the screen. Astu va? So Maitreyi, arambam karvatu. Harshita upavishati aham upavishami. Jai Ganesh. Rajaraman uttishtati aham uttishtami. Uttishtami. So use a verb that you have not said before from the list, okay?
परन्तु don't look at the list, something else. अस्तु वा? नन्दिता. गौरी पिबति अहं पिबामि. उत्तमं. राम. शिवः नयति अहं नयामि. उत्तमं. देविका भगिनी. म्यूट् मध्ये अस्ति भवती. सीता हसति अहं हसामि. उत्तमं. शान्ति भगिनी. गुरु गोविन्दन् वदति अहं वदामि. अस्तु. गोविन्दः वदति अहं वदामि. अस्तु. अमूल्या महोदय. सः पृच्छति अहं पृच्छामि. सम्यक्. उमेश. राहुल रोदति अहं रोदयामि. रोदिमि. रोदिमि. राहुलः रोदिति अहं रोदिमि. शुभश्री. अनम्यूट भगिनी. गीता पठति अहं पठामि. सम्यक्. मीरा भगिनी. महोदय तर्जयति अहं तर्जयामि. तर्जयति तर्जयामि. तर्जयति तर्जयामि. सम्यक्. उत्तमं. किरण. रामः क्रीणति अहं क्रीणामि. रामः क्रीणाति अहं क्रीणामि. उत्तमं. श्रीकान्त. गजः स्मरति अहं स्मरामि. उत्तमं. प्रिया. माता पूजयति अहं पूजामि. रघुनाथ. गोविन्दः पृच्छति अहं वदामि. अस्तु. आत्रेय. सा त्यजति अहं त्यजामि. सम्यक्. हरिप्रिया. रेखा पूजयति अहं पूजयामि. राघवन. रामः गच्छति अहम् आगच्छामि. अस्तु. ऋचा. राधा पश्यति अहं पश्यामि. उत्तमं. बालाजी. कृष्णः नयति अहं नयामि. कल्पना. गीता वदति अहं वदामि. उत्तमम्. अनन्त. रामः तिष्ठति अहं तिष्ठामि. रम्या. कृष्णः आहयति अहम् आहयामि. अस्तु. लावण्य. का प्रक्षालयति अहं प्रक्षालयामि. अस्तु. ऋतु. सः गायति अहं गायामि. सम्यक्. श्याम. दशरथः शक्नोति अहं शक्नोमि. वीणा भगिनी. भवान् स्वीकरोतु अहं स्वीकरोमि. भवान् स्वीकरोति अहं स्वीकरोमि. उत्तमम्. अस्तु. स्वीकरोति स्वीकरोमि. स्वीकरोमि. तत्र सः गच्छति, सा गच्छति, तत् गच्छति, एषः गच्छति, एषा गच्छति, एतद् गच्छति, भवान् गच्छति. राघवन महोदय. भवान् गच्छति. रम्या. भवती गच्छति. रामः गच्छति. सीता गच्छति. जानकी गच्छति. वाहनं गच्छति. गच्छति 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 गच्छति. सर्वत्र गच्छति. अहं गच्छामि. अहं गच्छामि. अन्यत्र सर्वत्र गच्छति गच्छति गच्छति. अस्तु वा? अस्तु.
पुनः अग्रे सरामः। गच्छति गच्छामि। राघवन् महोदय कृपया उत्तिष्ठतु। राघवन् जी कृपया उत्तिष्ठतु, कृपया उत्तिष्ठतु। राघवन् जी कृपया उपविशतु, उपविशतु, उपविशतु। मीरा महोदय कृपया पठतु, कृपया पठतु, अभ्यासपुस्तकं पठतु, कृपया पठतु। आत्रेय आत्रेय उत्तिष्ठतु, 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 गच्छतु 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 गच्छतु, आगच्छतु आगच्छतु, उपविशतु। राघवन् महोदय उत्तिष्ठतु, प्रार्थना। आत्रेय उत्तिष्ठतु, आज्ञा, प्रार्थना, आज्ञा। तु इति भवति, अस्तु वा? समानमेव, तत्र केवलं यथा वदामः तथा। प्रार्थना अथवा आज्ञा। वीणा भगिनी कृपया गायतु। शान्ति भगिनी कृपया पश्यतु। जय गणेश वदतु। मैत्रेयी भगिनी खादतु। किरण్ उत्तिष्ठतु। मास्तु मास्तु। ऋचा भगिनी हसतु। श्रीकान्त गच्छतु। नन्दिते भवती पठतु। अमूल्य महोदय कृपया भवान् एतत् कार्यं करोतु। तु इति प्रयोगः, अस्तु वा? आज्ञा, प्रार्थना। पठति, सः पठति, सा पठति, रामः पठति। सामान्यं वाक्यम्। अहं पठामि, तत्रापि सामान्यं वाक्यं। पठतु, तत्र तु तत्र किम् आज्ञा अथवा प्रार्थना भवति। तदपि एकः भवति अभिमुखं, सः इत्युक्ते तम् उद्दिश्य वदामः। देविका महोदये पठतु, मीरा महोदये पठतु अथवा लिखतु, राघवन् महोदय खादतु, रम्या भगिनी उत्तिष्ठतु, तथा। प्रार्थना अथवा आज्ञा, तु इति प्रयोगः, अस्तु वा? इदानीं वयम् अभ्यासं कुर्मः। अमूल्य महोदय कालं 2 अस्ति किल, पश्यामः। पठति, पठतु, अस्तु वा? पठतु, अस्तु वा? अमूल्य महोदय कृपया पठतु। इदानीं तत्र एकमेकं वाक्यं वदामः, अस्तु वा? अमूल्य महोदय कृपया पठतु। अनन्तरम् अमूल्य महोदय वदति आं पठामि इति, अस्तु वा? तत्र सम्भाषणम्। अहं वदामि पठतु, कृपया पठतु। सः वदति आम् अहं पठामि, आम् अहं पठामि। अमूल्य महोदय कृपया पठतु। आम् अहं पठामि। इदानीं किं कुर्मः? प्रथमं तु प्रार्थना एव भवतु, अनन्तरम् आज्ञा, अस्तु वा? तद् चिन्तयामः। अमूल्य श्याम क्रीडति। श्याम महोदय क्रीडतु, कृपया क्रीडतु। अहं क्रीडामि। अस्तु। श्याम प्रिया भगिनी तत्र एवं कुर्मः। यदा कदापि एवम् अभ्यासः भवति, विल् स्किप् रो 3 भवति and रो 4 अस्ति, अस्तु वा? Some reason is there, we will skip those two. प्रिया भगिनी लिखतु। कृपया लिखतु। कृपया लिखतु। आम् अहं लिखामि। प्रिया वीणा। वीणा भगिनी कृपया खादतु। आम् अहं खादामि। सो तत्र आम् अहं खादामि अथवा न अहं न खादामि, तदपि शक्यते, अस्तु वा? सो वाक्यद्वयम्, आम् अहं खादामि अथवा न अहं न खादामि, तदपि भवति।
अस्तु वा? उदाहरणम् अत्र हरिप्रिया नात्रेय, हरिप्रिया वदति खादतु, आत्रेय वदति न अहं न खादामि, हरिप्रिया वदति खादतु खादतु इति वदति, आत्रेय न न न न इति वदति। तदेव मैत्रेयी जयगणेश, मैत्रेयी वदति मा खादतु, जयगणेश न खादामि। अस्तु, वीणा देविका। देविका भगिनी कृपया मिलतु। अनम्यूट करोतु भगिनी। अहं मिलामि। हाँ, देविका मीरा। मीरा भगिनी हसतु। कृपया हसतु। कृपया हसतु। अहं न हसतु, हसामि। हसामि न अहं न हसामि। अस्तु। अहं रोदिमि रोदिमि रोदिमि। अस्तु, मीरा राघवन्। भवतु राघवन्, तत्र look at the column, right? Column 2 क्रमशः। राघवन् भवानो मिलति, मिलतु भवान्, कृपया मिलतु। कृपया मिलतु। अनम्यूट राघवन जी। आम् अहं मिलामि। अस्तु, राघवन। रम्या। रम्या भगिनी हसतु, कृपया हसतु। आम् हसामि। आम् अहं हसामि। अहं हसामि। तत्र पदद्वयम्, आम् अहं हसामि। पदत्रयम् अस्ति, वाक्यपदत्रयम्। आम् इति एकं पदम्, अहम् इति द्वितीयं पदम्। रम्या ऋचा। ऋचा भगिनी कृपया निन्दतु। आम् अहं निन्दामि। न अहं न निन्दामि। ऋचा भगिनी तत्र गृहे तत्र भवती विवाहिता किल, इत्युक्ते गृहिणी किल, मीन् पतिः अस्ति। आम्। तर्हि सम्यक्, अहं निन्दामि। Nindami is saying bad of someone. No, scolding. Scolding. Richa, Kiran. Kiran Bhagini, कृपया तत्र लिस्ट् पश्यतु, लिस्ट् निन्दति अनन्तरं किम् अस्ति? कृपया स्वीकरोतु। अहं स्वीकरोमि। सम्यक्। किरण जय गणेश। जय गणेश महोदय, what does that mean? Kripaya. What does that mean? What is that? Yeah, whenever in English, if you want somebody to do something, what do you say? What's the magic word that you use? Please. Okay. Thank you for that. Kripaya dhavatu. Na aham na dhavatu. Dhavami. Dhavami. सम्यक्। जय गणेश मैत्रेयी। मैत्रेयी पत्नी कृपया पठतु। अहं न पठामि। अस्तु, सम्यक्। मैत्रेयी नन्दिता। नन्दिता भगिनी कृपया आनयतु। अहं न आनयामि। अस्तु, नन्दिता श्रीकान्त। नयतु। अस्तु, उत्तमं। नन्दिता
तत्र सेग्वे दत्तवती तत्र इदानीं किञ्चित् परिवर्तनं कुर्मः। एतावत्पर्यन्तं प्रार्थना आसीत्, कृपया करोतु, कृपया स्वीकरोतु, कृपया गायतु, कृपया पठतु। इदानीम् आज्ञा भवतु, करोतु, आगच्छतु, तथा किञ्चित् टोन् अनन्तरं कृपया अपि मास्तु। अस्तु वा? नन्दिता श्रीकान्त्। श्रीकान्त् महोदय नयतु। नयतु? न अहं नयामि। न अहम् आम् अहं नयामि। आम् अहं नयामि। सम्यक्। श्रीकान्त् राम् आज्ञा। राम महोदय उत्तिष्ठतु। आम् अहम् उत्तिष्ठतु। उत्तिष्ठामि किल? अत्र पूर्वं किम् आसीत्? रामः गच्छति, अहं गच्छामि। तत्र गच्छति गच्छामि। अत्र किमस्ति? पठतु इति आज्ञा, तदा अहं पठामि इत्येव तत्र उत्तरं। तत्र अन्यत् किमपि न भवति। सो पठति पठामि इत्येव तत्र भवति। पठामि, नयामि, हसामि, लिखामि, स्वीकरोमि, पिबामि, उपविशामि, उत्तिष्ठामि, तथा। अस्तु वा? पुनः श्रीकान्त् राम्। राम महोदय उत्तिष्ठतु। आम् अहम् उत्तिष्ठामि। सम्यक्। राम् उमेश। उमेश महोदय पिबतु। पिबतु। आम् पिबतामि। अहं पिबामि। पिबामि। उमेश ऋतु। ऋतु कृपया त्यजतु। त्यजतु, कृपया त्यजतु। आज्ञा प्रार्थना मास्तु, आज्ञा त्यजतु। ओके, त्यजतु। त्यजतु। आम् अहं त्यजामि। त्यजामि। ऋतु रघुनाथ। What is त्यजामि or त्यजतु meaning? तत्र दूरवाणी अस्ति। दूरवाणी। अहं त्यजामि गच्छामि। रामः सीतां त्यजति। रामः सीतां त्यजति। त्यजति। अनन्तरं भक्तः काशी गच्छति, मधुरं त्यजति। मधुरखादनं त्यजति। त्यजति। अस्तु। ऋतु रघुनाथ। That means giving up. Tyajati means giving up. No. तत्र क्रियापदकोष्टकम् अस्ति किल? तत्र अस्ति अन्तिमकालं। Look at the last column. You don't have to say it here. Look at it and read it and understand. Ritu and Raghunath. Raghunath Mahoday nidratu. निद्रातु। न अहं न निद्रामि। निद्रामि। तदेव हरिप्रिया वदति, आत्रेय निद्रातु, निद्रा समयः। आत्रेय वदति न अहं न निद्रामि। रघुनाथ बालाजी। बालाजी महोदय ददातु। आम् अहं ददामि। बालाजी अनंत। महोदय करोतु। कार्यं करोतु। करोतु। आम् अहं कार्यं करोमि। करोमि। अनंत कल्पना। भगिनी कृपया क्रीडतु। अहं क्रीडामि। आम् अहं क्रीडामि। आम् अहं क्रीडामि। कल्पना आत्रेय। आत्रेय इच्छतु। अहं इच्छामि। अस्तु उत्तमं। हरिप्रिया अनन्तरं सारी आत्रेय हरिप्रिया। स्मरतु।
आम् अहं स्मरामि। अस्तु हरिप्रिया लावण्य लावण्या भगिनी प्रेषयतु। आम् अहं प्रेषयामि। अस्तु उत्तमं लावण्या शुभश्री शुभश्री भगिनी धावतु। न अहं धावामि न न धावामि धावामि सम्यक् उत्तमं तत्र एवं गच्छति गच्छामि गच्छतु इति तत्र रामः गच्छति अहं गच्छामि भवान् गच्छतु गच्छतु आज्ञा प्रार्थना अथवा आज्ञा गच्छति गच्छामि गच्छतु एकं द्वे त्रीणि चत्वारि पञ्च षड् सप्त अष्ट नव दश पुनः एकं द्वे त्रीणि चत्वारि पञ्च षड् सप्त अष्ट नव दश पुनः एकं द्वे त्रीणि चत्वारि पञ्च षड् सप्त अष्ट नव दश पुनः एकं त्रीणि चत्वारि वदन्तु पञ्च षड् सप्त अष्ट नव दश रिवर्स् गेर् दश नव अष्ट सप्त षड् पञ्च चत्वारि त्रीणि द्वे एकं पुनः एकं द्वे त्रीणि चत्वारि पञ्च षड् सप्त अष्ट नव दश संख्या पुनः एकं द्वे त्रीणि चत्वारि पञ्च षड् सप्त अष्ट नव दश एकादश द्वादश त्रयोदश चतुर्दश पञ्चदश षोडश सप्तदश नवदश विंशतिः पुनः वदामः एकतः विंशतिपर्यन्तं पुनः वदामः एकं द्वे त्रीणि चत्वारि पञ्च षड् सप्त अष्ट नव दश एकादश द्वादश त्रयोदश चतुर्दश पञ्चदश षोडश सप्तदश अष्टादश नवदश विंशतिः इदानीं कः वदति एकं द्वे दश पर्यन्तं कः वदति मैत्रेयी वदति वा वदतु एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश सम्यक् दश पर्यन्तं जय गणेश पुनः भवान् वदतु दश पर्यन्तम् एकं द्वा द्वे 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 त्रीणि चत्वारि पञ्चम पञ्च षट् सप्त सप्त अष्ट नव दश उत्तमम् उत्तमम् आत्रेय भवान् वदति वा एकं द्वे एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश उत्तमं हाईफै ददातु हरिप्रिया भगिनी सम्यक् उत्तमम् उमेश एकं द्वे त्रीणि चत्वारि पञ्च सप्त अष्ट सप्त अष्ट नव दश उत्तमं मीना महोदय एकं द्वे त्रीणि
चत्वारि पञ्च षष्ट सप्त अष्ट नव दश दशः न दश षड् षड् दश दश सम्यक् उत्तमं प्रिया भगिनी एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश उत्तमं पुनः एकवारं सर्वे वदामः एकं द्वे चत्वारि नव दश एकादश द्वादश त्रयोदश चतुर्दश पञ्चदश षोडश नवदश विंशतिः यथा रामः विंशतिः तथा विंशतिः उत्तमं समयः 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 कः समयः समयः पञ्चवादनं पञ्चवादनं समयः कः समयः षड्वादनं समयः कः समयः सप्तवादनं समयः कः समयः अष्टवादनं समयः कः समयः नववादनं समयः नववादनं समयः कः समयः दशवादनं दशवादनं मैत्रेयी समयः कः समयः अष्टवादनं सम्यक् उत्तमम् उत्तमं तत्र वीणा भगिनी समयः कः समयः नववादनं सम्यक् एकक्षणं योजयामि सम्यक् अस्ति अस्तु क्षम्यताम् अस्तु देविका भगिनी समयः कः समयः सप्तवादनं सम्यक् उत्तमं समयः सप्तवादनं ऋचा भगिनी समयः कः समयः पञ्चवादनं सम्यक् ऋचा भगिनी प्रिया भगिनी ऋचा भगिनी प्रश्नं पृच्छति समयः कः प्रिया भगिनी उत्तरं वदति अस्तु वा ऋचा भगिनी प्रश्नः प्रिया भगिनी समयः कः समयः षड्वादनं सम्यक् समयः इदानीं तत्र एकः प्रश्नः एकं तत्र उत्तरं प्रश्नः तु समयः कः उत्तरं किमपि भवतु पञ्चवादनं षड्वादनं केवलं पञ्च अनन्तरं न पूर्वं पञ्चवादनं षड्वादनं सप्तवादनं एकादशवादनं द्वादशवादनं पञ्चतः द्वादशपर्यन्तम् अस्तु वा अमूल्य महोदय समयः कः किमपि वदतु समयः कः अनम्यूट अमूल्य समयः दशवादनं अमूल्य नवनीत अमूल्य नवनीत महोदय समयः कः सप्तवादनं समयः सप्तवादनं नवनीत मीरा महोदय समयः कः समय एकदश वादनं एकादशवादनं पुनः मीरा महोदय पुनः वदतु समयः एकादशवादनं समयः एकादशवादनं सर्वे वदन्तु
वादनं वदन्तु वादनं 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 तथा वादनं तबलावादनं तबलावादनं मृदङ्गवादनं तथा वीणावादनं वादनं वादनं एकादशवादनं पुनः नवनीता मीरा पुनः समयः कः? मीरा उत्तरं समयः एकादश वादनं एकादशवादनम् अस्तु मीरा राघवन् समयः कः? समयः 12:00 एकक्षणं तत्र मीरा भगिनी प्रथमं पृच्छतु अनन्तरं भवान् वदतु अस्तु वा मीरा भगिनी पुनः समयः कः? समयः 12:00 सम्यक् राघवन् रम्या यत्किमपि रम्या वदन्तु भगिनी केवलं समयः 5 6 7 8 9 10 11 12 अस्तु वा राघवन् रम्या रम्या भगिनी समयः कः समयः 10:00 राघवन् महोदय कः समयः कः समयः 10:00 रम्या वीणा समयः कः समयः 9:00 वीणा प्रिया प्रिया भगिनी समयः कः? समयः 8:00 प्रिया ऋचा ऋचा भगिनी समयः कः? समयः 9:00 ऋचा किरण किरण भगिनी समयः कः? समयः 8:00 किरण जगणेश जय गणेश महोदय समयः कः? समयः 10:00 जय गणेश मैत्रेयी मैत्रेयी समयः कः? समयः कः? समयः कः? समयः 11:00 मैत्रेयी शान्ति शान्ति भगिनी समयः कः? समयः 12 वाहनं वादनं वादनं शान्ति श्याम श्याम महोदय समयः कः? समयः 7:00 श्याम बालाजी महोदय समयः कः? समयः 4:00 महोदय 5 to 12 पुनः श्याम बालाजी महोदय समयः कः? समयः 3:00 महोदय लीव आउट 1 2 3 4 5 to 12 ओनली पुनः श्याम बालाजी महोदय समयः कः? समयः 11:00 सम्यक् 11:00 बालाजी अनंत महोदय समयः कः? समयः 5:00 so one more time all of us saying whenever everybody is saying, are we still doing it? Yes, we should keep on doing it because so many people said kaha and we don't say kaha, then we're not following it. We need to pay attention, correct? Ananta and Kalpana. कल्पना भगिनी समयः कः? समयः 10:00 कल्पना आत्रेय आत्रेय महोदय समयः कः? आत्रेय बालकः आत्रेय पर्याप्तम् आत्रेय समयः कः? 7:00 समयः 7:00 समयः 7:00 आत्रेय हरिप्रिया समयः कः? समयः 8:00 हरिप्रिया ऋतु
ऋतु भगिनी समयः कः? समयः 10:00 ऋतु उमेश महोदय समयः कः? समयः 7:00 उमेश नंदिता नन्दिता समयः कः? समयः 7:00 नंदिता श्रीकांत श्रीकान्त महोदय समयः कः? समयः 11:00 श्रीकांत राम राम महोदय समयः कः? समयः 7:00 राम शुभश्री शुभश्री भगिनी समयः कः? अनम्यूट शुभश्री सारी समयः 10:00 शुभश्री लावण्य लावण्या भगिनी समयः कः? समयः 7:00 लावण्य देविका भगिनी समयः कः? समयः 5:00 देविका गोविंद गोविंद महोदय समयः कः? समयः 1:00 समयः 1:00 पंचवादनम संख्या 5 समयः 5:00 समयः 6 क्षम्यतां संख्या 6 समयः 6:00 संख्या 7 समयः 7:00 संख्या 8 समयः 8:00 संख्या 9 9:00 समयः 9:00 10 10:00 11 11:00 12 12:00 संख्या 5 6 7 8 9 10 केवलं वादनं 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 संख्या 1 समयः 1:00 एकवादनं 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 संख्या 1 समयः 1:00 संख्या 2 समयः 2:00 समयः 2:00 2 एकं एक समयः संख्या 3 समयः 3:00 समयः 3:00 समयः 3:00 संख्या 4 समयः 4:00 समयः 4:00 एकं 1:00 द्वे 2:00 त्रीणि 3:00 4 4:00 भेदः तत्र अमूल्य महोदय समयः कः? अमूल्य महोदय अमूल्य अमूल्य नवनीता समयः कः? अमूल्य पृच्छतु नवनीता महोदय समयः कः? समयः 12:00 द्विवादनं अस्तु अस्तु तत्र नवनीता नवनीता पृच्छतु समयः कः? कं पृच्छामि? देविका ओ महोदय समयः कः? समयः 3:00 सम्यक् उत्तमं तत्र देविका मीरा भगिनी समयः कः? समयः चतुर्वादनं चतुर्वादनं प्रोड्यूसर मूवी चतुर्वादनं मीरा रम्या किमपि वदतु एकवादनं द्विवादनं त्रिवादनं चतुर्वादनम् अस्तु वा मीरा रम्या समयः कः? भजनी समयः कः? समयः 1:00 सम्यक् रम्या ऋचा
शीघ्रं शीघ्रं समयः ऋचा भगिनी समयः कः? समयः 2:00 ऋचा किरण समयः कः? समयः 4:00 सम्यक् किरण जय गणेश जय गणेश महोदय समयः कः समयः 2:00 सम्यक् जय गणेश मैत्रेयी मैत्रेयी समयः कः समयः 3:00 मैत्रेयी शान्ति समयः कः समयः 1:00 शान्ति वीणा वीणा भगिनी समयः कः? समयः 2:00 वीणा प्रिया प्रिया भगिनी समयः कः? समयः 2:00 अस्तु प्रिया रघुनाथ महोदय समयः कः? समयः 4:00 रघुनाथ हरिप्रिया हरिप्रिया भगिनी तत्र समयः कः समयः कः समयः 2:00 उत्तमं हरिप्रिया आत्रेय समयः कः? समयः 3:00 त्रिवादनं नास्ति समयः त्रिवादनं नास्ति समयः क्रीडा समयः क्रीड़ा मतलब खेलने का क्रीडा समयः अहं वदामि क्रीडा समयः हरिप्रिया भगिनी वदति न न होम्वर्क् समयः अस्तु समयः एकवादनं वदन्तु एकवादनं मिलिटरी मध्ये त्रयोदशवादनमपि भवति मिलिटरी नास्ति 12 अस्तु वा पुनः समयः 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 कः समयः समयः समय समयः समयः सपाद चतुर्वादनं सपाद समयः सपाद चतुर्वादनं समयः सपाद चतुर्वादनं सपाद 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 पाद पाद सपाद सपाद चतुर्वादनं समयः सार्ध चतुर्वादनं समयः सार्ध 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 चतुर्वादनं समयः पादोन पादोन पाद ऊन पादोन पंचवादनं समयः पादोन पंचवादनं समयः पंचवादनं समयः पंचवादनं समयः सपाद पंचवादनं समयः सार्ध षड्वादनं समयः पादोन सप्तवादनं समयः क्षम्यतां षड्वादनं सप्तवादनं षड्वादनं समयः षड्वादनं समयः षड्वादनं समयः सपाद समयः सार्ध षड्वादनं समयः पादोन सप्तवादनं समयः सप्तवादनं रम्या भगिनी समयः कः सपाद सप्तवादनं सम्यक् उत्तमं मैत्रेयी समयः कः समयः सार्ध सप्तवादनं जय गणेश समयः कः समयः पादोन अष्टवादनं सम्यक् उत्तमं नन्दिता समयः कः समयः 8:00 सम्यक् ऋचा समयः कः समयः सपाद अष्टवादनं किरण समयः कः समयः सार्ध अष्टवादनं सार्ध अष्टवादनं श्रीकान्त समयः कः समयः पादोन नववादनं उत्तमं बालाजी समयः कः
समयः नववादनं नववादनम् सम्यक् ऋतु समयः कः सपाद नववादनम् सम्यक् राम समयः कः सार्ध नववादनम् समयः सार्धनववादनं कल्पना महोदय समयः कः पादोन दशवादनम् उत्तमम् उमेश समयः कः समयः 10 दशवादनं समयः दशवादनम् अस्तु वा उत्तमम् एषः नवनीतः एषः पुरुषः एषः रामः रामः अपि पुरुषः एषः बालाजी एषः बालाजी क्षम्यतां बालाजी एषः अपि पुरुषः एषः उमेशः एषः अपि पुरुषः एषः अनन्तः एषः अपि पुरुषः एषः अमूल्यः एषः अपि पुरुषः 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 पुरुषाः पुरुषाः पुरुषः पुरुषाः नवनीतः पुरुषः एकः पुरुषः रामः पुरुषः बालाजी महोदयः पुरुषः अमूल्यः पुरुषः अनन्तः पुरुषः उमेशः पुरुषः पुरुषाः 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 सः पुरुषः सः पुरुषः सः पुरुषः सः पुरुषः सः पुरुषः सः पुरुषः सः ते पुरुषाः सः ते सः पुरुषः ते पुरुषाः पुरुषः पुरुषाः पुरुषः एकवचनं पुरुषाः बहुवचनं पुरुषः पुरुषाः अस्तु पुरुषः पुरुषाः वृक्षः वृक्षाः वृक्षः वृक्षाः चषकः चषकाः चषकः चषकाः चमसः चमसाः दीपः ग्रामः ग्रामाः दर्पणः दर्पणाः दर्पणः दर्पणाः घटः घटाः करण्डकः भारतदेशः अमेरिका देशः केनडा देशः जर्मनी देशः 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 देशाः देशः देशाः रामः रामाः बालकः शिक्षकः वैद्यः वैद्याः तथैव महिला देविका महिला रम्या महिला ऋचा महिला मैत्रेयी महिला शांति महिला महिला महिलाः महिला महिला महिलाः महिला महिलाः चालिका शिक्षिका बालिका गायिका गायिकाः उत्पीठिका पांचालिका पांचालिकाः सान होसे मर्क्यूरी न्यूज़ न्यूयॉर्क टाइम्स लंदन टाइम्स वार्तापत्रिका वार्तापत्रिका वार्तापत्रिकाः वार्ताः वार्ताः सीता सीताः जानकी जानकी जानक्यः जानक्यः जानक्याः न जानकी जानक्यः लेखनी
लेखन्यः लेखन्यः दूरवाणी दूरवाण्यः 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 घटी घट्याः न घट्यः सो जानकी ई गच्छति जानक्यः जानक्यः मैत्रेयी मैत्रेय्यः अस्तु वा पुनः कर्तरी दर्वी दर्व्यः दर्व्याः न दर्व्यः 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 वाहनं वाहनानि वाहनं वाहनानि पुष्पं पुष्पाणि फलं फलानि गृहं गृहाणि नगरं नगराणि मन्दिरं मन्दिराणि द्वारं द्वाराणि यानं यानानि यानानि यानं यानानि कुञ्चिका कुञ्चिका कुञ्चिकाः पुस्तकं पुस्तकानि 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 कूपी कूप्याः न कूप्यः सो एकवचनं बहुवचनम् अस्तु वा अस्मिन् सप्ताहे प्राक्टीस् कुर्वन्तु अत्र अभ्यासं कुर्वन्तु तत्र 1.3 अस्ति किल 1.3 अत्र वस्तूनि सन्ति दर्पणः उदाहरणम् अहं वदामि भवन्तः वदन्तु दर्पणः पादत्राणं जवनिका कर्तर्यः 1.3 and 4.1. So these two pages, right, 1.3 and 4.1, they are very, very important pages. Kimartham itukte, on single page you have got 20 different, items in each of them, and also yatha Ramaha, Sita, Janaki, Vahanam, in that format. So tena kim bhavati evam bhinna abhyasaः एकवचन बहुवचन अभ्यासः अथवा गत सप्ताहे नवनीतः तत्र पाठितवान् किल रामः रामस्य सीता सीतायाः जानकी जानक्याः भिन्नरूपं तदपि यत्किमपि भवतु 1.3 and 4.1 very important pages तत्र भिन्नानां वाक्यानां निमित्तम् अथवा रूपाणां निमित्तं बहु उपयुक्तं भवति पुटद्वयं 1.3 section and 4.1 section अस्तु वा page 6 and page 18 so keep going back to that तेन किं भवति अभ्यासः भवति अस्तु वा so इदानीं अस्मिन् सप्ताहे एकवचनं बहुवचनम् अत्र एकवचने अस्ति भवन्तः बहुवचने वदन्तु अस्तु वा तदस्ति अनन्तरं समयः समयः कः समयः एकवादनं समयः सपादे एकवादनं समयः सार्ध एकवादनं समयः पादोन द्विवादनं तथा गत्वा गत्वा समयः 12वादनं समयः सार्ध 12वादनं समयः पादोन एकवादनं समयः एकवादनं फुल 24 hours cycle तथा अस्तु वा अभ्यासः द्वितीय अभ्यासः अनन्तरं तृतीय अभ्यासः रामः गच्छति अहं गच्छामि भवान् गच्छतु तत्र रामः गच्छति एकं वाक्यम् अहं गच्छामि द्वितीयं वाक्यम् अनन्तरम् आज्ञा प्रार्थना तु अस्तु वा ति मी तु तथा वाक्यचतुष्टयं ति इति एकं वाक्यं रामः गच्छति मी इति एकं वाक्यम् अहं गच्छामि तु इति वाक्यद्वयं प्रार्थना गच्छतु कृपया गच्छतु आज्ञा गच्छतु इति अवगतं चत्वारि वाक्यानि सो तत्र गृहे ये भवन्ति किल
तैः सह सम्भाषणं कुर्वन्तु। अस्तु वा? अत्र विरमामः, समयः जातः, क्षम्यतां, विलम्बः अपि पुनः अभवत्। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। शुभरात्रिः। प्रश्नाः सन्ति चेत् इदानीं